దేవి నవరాత్రుల్లో ఏడవ రోజు మనకి దుర్గామాత కాళరాత్రి మాతగా మనకి దర్శనమిస్తుంది ఆ రోజు మనం కాళరాత్రి మాతను ఈ ధ్యాన శ్లోకాలతో ధ్యానించుకుంటే అమ్మ అనుగ్రహం మనకు లభిస్తుంది రండి కాళరాత్రి మాత ధ్యాన శ్లోకాలను మనం పఠిద్దాం ఓం దేవి కాళరాత్రి జపాకర్ణ पुरा नग्नाखरास्थिता लम्बोष्ठीकर्णिकाकर्णि तैलाभ्यक्तशरीरिणी कामपादोल्लसल्लोहा लताकण्टकभूषणां वर्धन्मूर्धध्वजाकृष्णां कालरात्रिर्भयङ्करी या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः कराळवदनां घोरं मुक्तकेशीचतुर्भुजां कालरात्रिं कराळिङ्का दिव्यं विज्युन्माला विभूषितां दिव्यलोहवज्रखड्गा मा घोर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोद्ध्वाघः पर्णिकां ममां महामेघप्रभां श्यामां तक्षा चैव गार्धभारूढां घोरदंशाकराळस्थां पीनोन्नतपयोधरां सुखप्रसन्नवदनां स्मेरान्नसरोरुहां एवं स चिन्तयेत् कालरात्रिं सर्वकामसमृद्धिदाम् ह्रीं कालरात्रिश्रीकराळी च क्लीं कल्याणी कलावती कालमाता कलिदर्पघ्नीं कमधीशकृपान्विता कामबीजपान्दाम् कामबीजस्वरूपिणी कुमतिघ्निकुलिनर्तिनाशिनीं कुलकामिनी क्लीं ह्रीं श्रीं मन्त्रवर्णेनां कालकण्टकघातिनी कृपामयी कृपाधारा कृपापारा कृपागमा इति श्रीकालरात्रिस्तोत्रम्